गतदिने अकसवर्णे दीर्घः इति सूत्रं विशदरूपेण वयं पठितवन्तः। अद्य एङ्गपदान्ताददि इति कौमुद्याः अनन्तरसूत्रं पठामः। एङ्गः पदान्तात् अति इति पदच्छेदः। तत्र अमिपूर्वः इति सूत्रात् पूर्वः इति अनुवर्तते। एवं पूर्वोक्तप्रकारेणैव एकपूर्वपरयोः इति अधिक्रियते। एवञ्च एकपूर्वपरयोः इत्यधिकारे किं सिद्ध्यति? पूर्वपरयोः एकः आदेशः भवति इति सिद्ध्यति। एवम् अत् इत्यस्य सप्तम्यन्तं भवति अति इति। तत्र अत् इति तपरकरणं। तपरकरणेन किं भवति? तपरस्तत्कालस्य इति सूत्रेण तत्कालस्य ग्रहणात् ह्रस्वः अकारः एव तत्र गृह्यते। एवं तस्मिन् निर्दिष्टे पूर्वस्य इति पूर्व सूत्रेण पूर्वपठित अस्माभिः पठितं पूर्वं तस्मिन् निर्दिष्टे पूर्वस्य नाम सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम् इति सिद्ध्यति इत्यतः किं भवति? अति इति सप्तमी एवञ्च अति इति सप्तमी विभक्तेः अत्र तस्मिन् निर्दिष्टे पूर्वस्य इत्यनेन अतिपरे इत्यर्थः लभ्यते। एवञ्च अस्य सूत्रस्य अर्थः कः? पदान्तात् एङः अतिपरे पूर्वरूपम् एकादेशः स्यात् इति अर्थः सूत्रार्थः लभ्यते। एवमेव कौमुद्यां सूत्रार्थः दत्तः। नाम पदान्तात् एङः अतिपरे पूर्वरूपम् एकादेशः स्यात् इति। अर्थात् पदान्तात् एङः नाम एङ् इति प्रत्याहारः ए ओ इत्येतौ द्वौ वर्णौ गृह्येते। अति इत्यस्य अतिपरे इत्यर्थः सिद्ध्यति। एवञ्च पदान्तात् एङः अतिपरे पूर्वपरयोः एकः पूर्ववर्णः आदेशः भवति इति। पदान्तात् एङः अतिपरे पूर्वपरयोः एकः पूर्ववर्णः आदेशः भवति इत्यर्थः लभ्यते। अनन्तरं वयम् अस्य उदाहरणं पश्यामः। उदाहरणं तत्र सिद्धान्तकौमुद्यां किं दत्तमस्ति? हरे अव इति स्थिते हरे इत्यत्र रेभात् परः एकारः वर्तते। एवम् अव इत्यत्र अकारः वर्तते। हरे अव इत्यत्र संहितायां सति किं भवति? हरे इत्यत्र यः एकारः अस्ति, अव इत्यत्र यः अकारः वर्तते, एतयोः द्वयोः अपि स्थाने किं भवति? पूर्ववर्णः। अत्र पूर्ववर्णः कः? एकारः पूर्ववर्णः। एवञ्च हरेव इति रूपं सिद्ध्यति। एवं विष्णो अव इति स्थिते तत्र पदान्तम् एङ् तत्र अस्ति। नाम इदानीं किमस्ति? विष्णो इत्यत्र ओकारः एङ् इति प्रत्याहारे अन्तर्भवति। एवं विष्णो अव इत्यत्र ओकारस्य अकारस्य च स्थाने विष्णो इत्यत्र अन्तिमः यः ओकारः वर्तते। एवं अव इत्यत्र आदिमः यः अकारः वर्तते। द्वयोः अपि स्थाने पूर्ववर्णः नाम ओकारः आदेशः भवति। विष्णोव इति रूपम्। अत्र पश्यन्तु, वयं पुस्तकेषु किं पश्यामः?
प्रायशः अवग्रहः नाम चिह्नं स्वीकृत्य पुस्तकेषु लिखन्ति। एवञ्च अवग्रहेण किं ज्ञायते? अवग्रहचिह्नेन अकारः तत्र अस्ति इति वत् भाति। अतः वस्तुतः अवग्रहचिह्नस्य आवश्यकता तत्र नास्ति। किं भवति? विष्णो अव इत्यत्र ओकारस्य अकारस्य च स्थाने ओकारः भवति इत्यतः तत्र अवग्रहचिह्नस्य आवश्यकता वस्तुतः नास्ति। विष्णोव इत्येव रूपम्। एवं सिद्धान्तकौमुदी बाह्यानि अपि उदाहरणानि वयम् अत्र परिशीलयितुं शक्नुमः। पश्यामः। अन्ते अपि किं भवति? अन्ते इत्यत्र एकारः वर्तते। एकारः एङ् इति प्रत्याहारे अन्तर्भवति। तस्मात् परः अकारः वर्तते। एवञ्च पूर्ववर्णः नाम एकारः अन्तेपि इति रूपं सिद्ध्यति। एवं मात्रे अर्पितम् इत्यत्र मात्रैर्पितम् इति रूपं सिद्ध्यति। रामो अहसत् इत्यत्र रामोहसत् इति रूपं सिद्ध्यति। मृगो अस्ति मृगोस्ति इति भवति। गोविन्दो अतिथिः इत्यत्र गोविन्दोतिथिः इति रूपं भवति। एवं दीर्घे अहनि इत्यत्र दीर्घेहनि इति रूपं सिद्ध्यति। सुन्दरे अम्बरे इत्यत्र सुन्दरेम्बरे इति रूपं भवति। एवं सो अस्ति इति जाते सोऽस्ति इति रूपं सिद्ध्यति। एवं गृहे अहम् इत्यत्र गृहेऽहम् इति रूपम् इति सिद्ध्यति। एवम् अत्र बहूनि उदाहरणानि वयं द्रष्टुं शक्नुमः। पुनः पश्यामश्चेत् मार्गे अन्यः मार्गेऽन्यः मे अम्बिके मेऽम्बिके रमे अन्तिके रमेन्तिके सो अयं सोऽयं को अपि कोऽपि रामो हसत् रामः अहसत् रामो अहसत् इति भवति। इदानीं तस्य स्थाने रामो अहसत् इत्यत्र रामो हसत् इति भवति। गोविन्दो अतिथिः अत्र गोविन्दोतिथिः इति भवति। दीर्घे अहनि दीर्घेहनि इति भवति। गृहे अहम् इत्यत्र गृहेऽहम् इति भवति। एवं बहूनि उदाहरणानि एवं वयं द्रष्टुं शक्नुमः। इदानीं पश्यन्तु एकं गृहकार्यार्थम् एकम् उदाहरणमहं ददामि। भगवद्गीतायाः एकः श्लोकः अस्ति। कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे येव स्थिताः प्रत्यनीकेषु योधाः। अत्र एतं सन्धिं परिशील्य भवन्तः अग्रिमकक्षायाम् आगच्छन्तु। इदानीं वयम् अत्र समापयामः। नमो नमः।